दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम् पटोज्ञः कथम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् नटेशसुरपूजितम् तव तु कुञ्चिताङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् विषयोन्मुखः शिवकपर्दिनम् सन्ततम् नित्यम् योगि मनः सरोजदल सञ्चारक्षमस्त्वक्रमः शम्भो तेन कथम् कठोरयमराट् वक्षः कवाटक्षतिः अत्यन्तम् मृदुलम् त्वदङ्घ्रियुगलम् हामे मनश्चिन्तयति एतल्लोचन गोचरम् कुरु विभो अस्तेन संवाहये मनोस्य कठिनम् तस्मिन्नटानीतिमत् रक्षायै गिरिसीम्नि कोमल